श्रीपरमात्मने नमः ॐ नमो भगवते वासुदेवाय नमः श्रीविष्णुसहस्रनां स्तोत्रम् ॐ विश्वं विष्णो वसट्कारो भूतभव्यभवत्प्रभु भूतकृद्भूतभृद्भावो भूत भूतात्मा भूतभावनः पूतात्मा परमात्मा च मुक्तानां परमं गतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदाम् नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वः शिवं स्थाणुभूतादिनिधि अव्ययः शम्भवो भावनो भर्ता प्रभवः प्रभु ईश्वरः स्वयंभू भो शम्भु आदित्यः पुष्कराक्षो महास्वनः धाता विधाता धातुरुत्तमः अप्रमेयो हृषिकेश पद्मनाभो अमरप्रभु विश्वकर्मा स्तविष्टास्तविरो ध्रुवः अग्राह्य कृष्णो लोहिताक्षः प्रतर्दनः प्रभूतत्रिक्कुभ धाम पवित्रं मङ्गलं परम् प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्ष कृतज्ञः कृत्य आत्मवान् शरणं शर्मा विश्वरेता प्रजाभवः अहं संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजह सर्वेश्वरः सिद्धः सिद्धिसर्वादि अच्युतः वृषाकपि अमीयात्मा सर्वयोगविनिःसृतः वसुवसुमना सत्यः शमात्मा शमितं शम अमोघपुण्डरेकाक्षो भृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रु विश्वयोनिशुचिश्रवाः अमृतः शाश्वतः स्ताणो वरारोहो महातपाः सर्वग सर्वविद्भानु विश्वक्षेनो जनार्दनः वेदो वेदविदम् अभ्यङ्गो वेदाङ्गो कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्योः चतुर्दृष्टा चतुर्भुजः भ्राजिष्णु भोजनं भोक्ता जगदादिजः अनघो विजयो जेता विश्वयोनी पुनर्वशु। उपेन्द्रो वामनः प्रांशु अमोघशुचि अतीन्द्र संग्रह सर्गो धृतात्मा नियमो यमः वेद्यो वेद्यः सदा योगी वीरः माधवो मधु अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिमहावीर्यो महाशक्तिमहाधृतिः अनिर्देश्यवपुः श्रीमान् अमेयात्मा महाधृधिक् महिश्वासो महीभर्ता श्रीनिवासः शतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिदमनो हंसः सुपर्णो भोजगोत्तमः हिरण्यनाभश्रुतपा पद्मनाभः प्रजापतिः अमृत्यु सर्वदृक्सिंह सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विश्वतात्मासुरारिः गुरुगुरुत्तमो धामः सत्यः सत्यपराक्रमः निमिषोऽनिमिषस्तृग्वि वाचस्पत्य उदारधी अग्रणीग्रामणिः श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः अहं संवर्तको वहिनि अनिलो धरणिधरः सुप्रसादा प्रसन्नात्मा विश्वधिक्विश्वभुक्विभु सत्कर्ता सत्कृतः साधु जह्नुनारायणो नरः असङ्ख्येयोप्रमेयात्मा विशिष्टशिष्टकृत्सुचिः सिद्धार्थसिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः व्रषाहि वृषभो विष्णु ब्रष्पर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महीन्द्रो वसुदो वसुः नेकरूपो बृहद्रूप शिपिविष्टः प्रकाशनः ओजः तेजो धृतिधरः प्रकाश आत्मा प्रतापनः हृद्धस्पष्टाक्षरो मन्त्रः चन्द्रासुभास्करदुतिः अमृतासुद्भवो भानु सुरेश्वरः औषधं जगतः सेतु सत्यधर्मपराक्रमः भूतभव्यभवत्नाथः पवनः अनलः कामः कामकृत्कान्तः कामः कामप्रदाप्रभो युगादिकृत्युगावर्तो नेकमायो महासनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टाविशिष्टशिष्टेष्ट शिखण्डी नहु वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुमहीधरः अच्युतः प्रार्थितः प्राणः प्राणदो वासवानुजः अपामनिद्रधिष्ठानम् अप्रमत्तः प्रतिष्ठितः स्कन्धः स्कन्धरो धुर्वो वरदो वायुवाहनः वासुदेवो बृहद्भानु आदिदेवः पुरन्दरः अशोक तारणः तार सूरः सौरी पद्म गर्भ पद्मीपद्मनिभेक्षणः पद्मनाभोऽरविन्दाक्षः पद्मगर्भशरीरभृत् महर्धिरुद्धवृद्धात्मा महाक्षो गरुडध्वजः अतुलह सरभो भीमा समज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीन्वांसमितिं जयः विक्षरो रोहितो मार्गो हेतुः दामोदरः सः महीधरो महाभागो वेगवान् अमितासनः उद्भवः शोभणो देवः श्रीगर्भपरमेश्वरः कर्णं कारणं कर्ता विकर्ता गहनो गुह व्यवसायो व्यवस्थानसंस्थानस्तानदो ध्रुवः पररिद्धि परमस्पष्टः तुष्टः पुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो न्येयो नयो अनयः वीराशक्तिमतां श्रेष्ठः धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदा पृथवा पृथुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरथोक्षजः ऋतुः कालः परमेष्टिपरिग्रह उग्रहसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारहस्तावरहस्ताणुः प्रमाणं बीजमव्ययम् अनर्थो महाकोशो महाभोगो महाधनः स्तविष्टो अभूधर्मयुपो महामख नक्षत्रनेमी नक्षत्रे छमछामः समीहनः यज्ञः इजो महिज्यश्च क्रतुः सत्रं शतां गतिः सर्वदर्शे विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमः सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदा सुहृत् मनोहरोजितः क्रोधो वीरबाहुबिदारणः स्थापनस्तवशो व्यापि नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्से रतगर्भोधनेश्वरः धर्मगुब्धर्मकृद्धर्मे सद् सत् अक्षर अक्षरम् अविज्ञातासहस्रांशु विधाता कृतलक्षणः गर्भस्तिनेमि सत्त्वस्ता शिङ्गो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देववृद्गुरुः उत्तरो गोपतिं गोप्ता ज्ञानगम्यपुरातनः शरीराभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपोऽमृतः सोमः पुरुजितः पुरुषत्तमः विनयो जयसत्यसङ्घो दादर्शः सत्त्वतां पतिः जीवो विनयतां साक्षी मुकुन्दोऽमितविक्रमः अम्भोनिधिरन्तात्मा अजो महारहा स्वाभाव्यो जितामित्रः प्रमोदनः आनन्दो नन्दनूनन्दः सत्यधर्मातिविक्रमः महर्षिकपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्तिदशाध्यक्षो महाशृङ्गः कृतात्कृत क्रता। महावराहो गोविन्द सुवेशकनकाङ्गति गुह्यो गम्भीरो गहनो गुप्तचक्रगदाधर वेधास्वाङ्गोजितः कृष्णो दृढः शङ्कर्षणोच्युतः वरुणो वारुणो वृक्ष पुष्कराक्षो महामनः भगवान् भगः नन्दी वनमाली हलायुध आदित्यो ज्योतिरादित्य सहिष्णुगतिशत्तमः सुधन्वा खण्डपरशुर दारुणो द्रविणप्रदः दिविस्प्रकः सर्वदृग्व्याशो वाचस्पति अयो निजः त्रिशामा श्यामघहश्याम निर्वाणभीखजम्भिष संन्यासकृच्छमः शान्तो निष्ठा शान्तिपरायणं शुभाङ्गशान्तिदस्त्राष्टा मुकुन्दा कुबलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिर्वते व्रतात्मा संक्षेप्ताक्षेमकृत् शिवः श्रीवत्सवक्षः श्रीवासः श्रीपतिः वरः श्रीदा श्रीसा श्रीनिवासः श्रीनिधि श्रीविभावनः श्रीधर श्रीकरः श्रीयः श्रीमान् लोकत्रयाश्रयः स्वक्षङ्गतानन्दो नन्दज्योतिर्गणेश्वर विजितात्मा विधेयात्मा सत्कीर्तिश्छिन्नसंशयः उदीर्णसंवृतः चक्षुर्नीशाश्वत स्थिरः भूषय भूषणो भूतिर्विशोकाशोकनाशनः अचिर्मनाचितः कुक्षो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नोमितविक्रमः कालनेमीनिहावीरः शौरी शौरीशूरजनीश्वरः त्रिलोकात्मा त्रिलोकेश केशवकेरिहा हरि कामदेवा कामपाल कामी कान्तकृतागमः अनिर्देश्यवपो विष्णो वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्म ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्राह्मी ब्रह्मज्ञो ब्रह्मणप्रियः महाक्रमो महाकर्म महातेजामहोरगः महाकर्तुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तभ्यप्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णपूरयितां पुण्यपुण्यकीर्तिरनामयः मनुजवस्तीर्थकरो वासुरेता वसुप्रदः वसुप्रदो वसुदेवा वसुर्वसुमनाहविः सद्गति सत्कृतिः सत्ता सद्भूतिः सत्परायणः सोरसेनो यदुश्रेष्ठ सन्निवासा सुयामुनः भूतवासो वासुदेवः सर्वासुनिलयो अनलः दर्पहा दर्पदो दृप्ता दुर्धरोऽथ पराजितः विश्वमूर्तिर्महामूर्तिर् दीप्तमूर्ति अमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिशदाननः एकोऽनैकशवः सवाकं किं यत्तत् मनुमुत्तमं लोकनाथो माधवो भक्तवत्सलः सुवर्णो वर्णो हेमाङ्गो वराङ्गचन्दनागतिः वीरहाविषमः शून्यो धृताशीरचलच्चलः अमानीमानदोमान्यो लोकस्वामी त्रिलोकधृक् सुमेधामेधजोधन्यः सत्यमेदाधराधरः तेजोवृषो धृतिधरः सर्वशस्त्रभृतां वरः प्रग्रहो निग्रहो व्यङ्गो नेकशृङ्गो गदाग्रजः चतुर्मूर्ते चतुर्बाहुर्चतुर्व्यूहचतुर्गतिः चतुरात्मा चतुर चतुर्भाव चतुर्वेदविदेकपात् समावर्तो अनिवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिह शुभाङ्गो लोकसारङ्गः सुतस्तुत्यवर्धनः इन्द्रकर्मा महाकर्म कृतकर्मा कृतागमः महा। उद्भवा सुन्दरः सुन्दरो रत्ननाभसुलोचनः अर्को वाचसनः शृङ्गे जयन्तः सर्वविजये सुवर्णविन्दुरक्षुभ्यः सर्ववाङ्गीगरेश्वरः महाहदो महागर्तौ महाभूतो महानिदा महा कुमुदः कुन्दरः कुन्द पर्जन्या पावनोऽनिलः अमृतांशोऽमृतवपुः सर्वज्ञ सर्वतोमुखः सुलभः सुब्रतः सिद्ध शत्रुजिच्छत्रुतापनः न्यग्रोधो ओदुम्बरो अस्वस् चाडुराद्रिनिषूदनः सहस्रार्चि सप्तजिह्वासप्तेधा सप्तवाहनः अमूर्तिर्नघो अचिन्त्यो भयकृद्भयनाशनः अणुबृहत्कुशस्थूलो गुणभृन्निर्गुणो महान् अधृतः स्वधृतः स्वस्य प्राग्वशो वंशवर्धनः भारभृत्कथितो योगी योगी स सर्वकामदः आश्रमाश्रमणः स्रामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयितां दमः अपराजितः सर्वसंहो नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायप्रियार्यो हर प्रियकृत्प्रीतिवर्धन विहाय सगतिर्ज्योतिः सुरुचिहृत् भुग्विभो रविलोचनः सूर्य सवितारविलोचनः अनन्तो हुतभुक्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विष्टा सदा मर्षि लोकधिष्ठानमद्भुतः सनातः सनातनतमः कपिलः कपिरव्ययः स्वस्ति दः स्वस्ति कृत्स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः औरुद्राकुण्डलीचक्रे विक्रमूर्जितशासनः शब्दातिक्सप्दश शिशिरः सर्वरिकरः अक्रूरपे सलो दक्षो दक्षिणदक्षिणावरः विद्वत्तमो भीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृततिः पुण्यो स्वस्वप्ननाशनः वीरः रक्षणः सन्तो अनन्तरूपो अनन्तरूपोऽन्तश्री जितमन्योभयापः चतुरस्रवो गम्भीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूभवो लक्ष्मि सुवीरो रुचिराङ्गदः जननो जन्म जन्मादि भीमो भीमपराक्रमः आधारनिलयोधाता पुष्पहासप्रजागरः ऊर्ध्वगसत्पथाचार प्राणदाप्रणवः प्रणः प्रमाणं प्राणनिलयः प्राणभृत्प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्ममृत्यो जरादिगः भूर्भुवः स्वरत्रुस्तार सविता प्रपितामह यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञकृतयज्ञे यज्ञभुगयज्ञसाधनः यज्ञान्तकृतयज्ञविह्य मननामननादेव च आत्मयोनि स्वयं जातो वैखानश्रमगायन देवकीनन्दनं तृष्टा शीतिशः पापनाशनः शङ्काभृन्नन्दके चक्रे सारङ्गवधन्वा गदाधरः रथांग सर्व युधा, वनमाली रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरायुध वनमालिगदिसार्ङ्गी शङ्खीचक्रीननन्दकी श्रीमान्नारायणो विष्णो वासुदेवोऽभिरक्षतु